हरि ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य एकविंशतितमं दिनं वयं प्रार्थनया आरभामहे। अत्र गतकक्ष्यायां तत्र श्लोकद्वयं वयं दृष्टवन्तः। तत्र वस्तुतः भगवतः उपदेशः आरब्धः। तत्र 11 श्लोके पण्डितानां कार्यं किं ते किं कुर्वन्ति तथा भवान् किं कुर्वन् अस्ति अथवा त्वं किं करोषि इत्येतत् प्रदर्शयति। पुनः अत्र शोकं मा कुरु इति आदिशति। तत्र वस्तुतः कृष्णः अत्र अशोच्येषु भवतः शोकः न करणीयः। भवान् तु प्रज्ञावादान् भाषसे अथवा त्वं प्रज्ञावादान् भाषसे, परन्तु पण्डिताः अगतासूंश्च न अनुशोचन्ति, न तत्र न शोकं कुर्वन्ति, परन्तु भवान् तु अशोच्येषु वस्तुषु अथवा अशोच्येषु भवान् शोकं करोति। अतः एवं तत्र वैपरीत्यं दर्शयित्वा तत्र अर्जुनः मूढः अस्ति इति तत्र प्रदर्शयति भगवान्। पुनः तत्र 12 श्लोके तत्र पुनः आत्मलक्षणं वक्तुम् आरभते। तत्र अहं पूर्वम् अपि आसम्, इतः परमपि भविष्यामि, तथैव भवान् अथवा त्वमपि इतः पूर्वम् आसीः, इतः परमपि भविष्यसि, तथा इमे जनाधिपाः अपि इतः पूर्वमपि आसन्, इतः परमपि भविष्यन्ति इति दृष्टम्। तत्र इतः पूर्वम् इत्यनेन अत्र शरीरजननात् प्राक् इति अस्माभिः अवगतम्। इत्युक्ते अस्माकं अस्मिन् लोके जननात् पूर्वमपि वयम् आस्म इति तत्र भावः। तथैव शरीरनाशात् परमपि वयं भविष्यामः। अतः अहं सर्वदा अस्मि, त्वं सर्वदा असि, ते सर्वे अपि सर्वदा भवन्ति। अतः अत्र किं वक्तुमिच्छति चेत् तत्र त्वम् इति वदामः चेत् त्वं नाम अत्र शरीरं न, शरीरं भिन्नं। शरीरस्य जननात् पूर्वं तथा शरीरस्य नाशात् परमपि त्वम् आसीः, त्वम् असि, त्वं भविष्यसि। अतः त्वं भिन्नः, शरीरं भिन्नम् इति तत्र प्रथमम् उपस्थापयति। तथा शरीरम् अनित्यं, यतः तस्य जननमस्ति, तस्य नाशः अपि भविष्यति, अतः शरीरम् अनित्यं। त्वम् अनित्यः, यतः तव जननं नास्ति वस्तुतः, तथा तव नाशः अपि न भविष्यति। इत्युक्ते त्वं पूर्वमपि आसीः, अधुनापि असि, अग्रे अपि भविष्यसि। अतः त्वं तन्नाम आत्मा नित्यः, अत्र शरीरम् अनात्मा अनित्यः। अत्र अयं सारः अत्र अस्मिन् श्लोके अस्माभिः दृष्टः। अधुना अत्र प्रश्नः भवति, आत्मा नित्यः, अहं भिन्नः, मम शरीरं भिन्नम् इति प्रथमं तत्र उक्तं। तथैव अहं नित्यः, मम शरीरम् अनित्यम् इत्यपि तत्र उक्तं। तदहं कथम् अनुभवामि इति प्रश्नं कुर्मः चेत् तत्र दृष्टान्तत्वेन 13 श्लोकः भवति। एकम् उदाहरणं दर्शयित्वा तद्वत् तव शरीरम् अनित्यं, त्वं नित्यः इति तत्र उपस्थाप्यते। अत्र द्वितीयाध्यायस्य 13 श्लोकः। देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा, तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति। तत्र पदच्छेदः।
देहिनः अस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिः धीरः तत्र न मुह्यति। अत्र देहिनोऽस्मिन् इत्यत्र विसर्गसन्धिः, विसर्गस्य उत्तरे पुनः ओकारादेशे पूर्वरूपसन्धिः। अस्मिन् यथा देहे कौमारं यौवनम् इत्यत्र अनुस्वारसन्धिः। पुनः देहान्तरप्राप्तिर्धीरस्तत्र वस्तुतः तत्र पारायणसमये तथा देहान्तरप्राप्तिः इति वदामः। अत्र सन्धिः भवति, अत्र रेफादेशः भवति विसर्गस्य। पुनः धीरस्तत्र पुनः विसर्गस्य सत्त्वं भवति। अस्तु, तावानेव अत्र सन्धिविचारः। अग्रे पदपरिचयं पश्यामश्चेत् देहिनः इत्यत्र देहिन् इति शब्दः। अत्र देहः अस्य अस्ति इति देही, on which has the शरीरम्। अत्र देहि इत्यनेन आत्मा इति ज्ञायते। अत्र आत्मनः शरीरम् आत्मनः अथवा देहः आत्मनः अस्ति इति कारणेन आत्मा देही भवति। तत्र पुनः षष्टि एकवचने देहिनः इति रूपम्, इत्युक्ते आत्मनः इति रूपम्। पुनः अस्मिन् यथा, पुनः देहे कौमारं यौवनम्। अत्र कौमारम् इत्येतत् कुमारस्य भावः। कुमारः इत्युक्ते बालः इति अर्थः। वस्तुतः तत्र व्युत्पत्तिं पश्यामः चेत् कुत्सितः मारः यस्मात् सः कुमारः इति उच्यते। इत्युक्ते अप्राप्त प्रजनन शक्तिमान् कुमारः इति उच्यते। यस्य प्रजननशक्तिः नास्ति सः कुमारः इति तत्र भावः। तादृशकुमारस्य भावः तद्धितप्रत्यये तत्र कौमारम् इति रूपम्। कौमारं नाम बाल्यम् इति तत्र अर्थः। पुनः यौवनम् इत्यत्र युवन् इति शब्दः। युवन् इत्यस्य तरुणः इति अर्थः। इत्युक्ते मध्यमवयस्थः इति तत्र अर्थः। तरुणः इति अर्थः। अत्र यूनः भावः, तरुणस्य भावः यौवनम् इति उच्यते। पुनः तत्र जरा इत्येतत् वृद्धत्वम् इति तत्र अर्थः। अतः अत्र कौमारं यौवनं जरा एतत् त्रयमपि तत्र भावार्थे एव इमे शब्दाः तत्र सन्ति। तथा देहान्तरप्राप्तिः, अत्र देहान्तरं नाम अन्यदेहः इति अर्थः। अत्र पुनः अव्ययभावे देहान्तरम् इति उच्यते। देहान्तरं नाम अन्यदेहः इति अर्थः। तस्य प्राप्तिः इति पुनः तत्पुरुषसमासः, अतः देहान्तरप्राप्तिः इति रूपम्। अन्यदेहस्य प्राप्तिः अथवा अन्यदेहस्य लाभः इति तत्र अर्थः। धीरः इति शब्दं वयं जानीमः, इत्युक्ते बुद्धिमान् इति सामान्य अर्थः अत्र, परन्तु अत्र तु पण्डितः इति उच्यते। अत्र यस्य आत्मज्ञानम् अथवा आत्मनिष्ठा अस्ति सः धीरः इति उच्यते। अत्र मुह्यति इत्येतत् अत्र मोहं न करोति इति अर्थः। अत्र शोकं न करोति इत्यपि अर्थं स्वीकर्तुं शक्नुमः। अस्तु, अग्रे अन्वयं पश्यामश्चेत् अत्र अस्मिन् देहे कौमारभावः अथवा कौमारं यौवनं जरा च सन्ति। अत्र अस्य देहिनः आत्मनः देहे, अत्र आत्मनः देहः so this dehinah is connected with it has anvaya with asmin deha. It doesn't have anvaya with kaumaram or yavanam. So dehinah atmanah dehah asmin dehe kaumaram asti yavanam asti jara asti. अत्र कौमारं न कुमारभावः अस्ति,
अत्र युवभावः अथवा तरुणभावः अस्ति अथवा तरुणत्वं भवति, पुनः जरा वृद्धत्वमपि भवति। यथा एते भावाः भवन्ति तथा देहान्तरप्राप्तिः अपरदेहप्राप्तिः अपि तथैव भवति इति सामान्यलक्षणं, सामान्य अर्थः तत्र। अर्थः अवगम्यते इति मन्ये। अत्र अस्मिन् देहस्य इमे भावाः भवन्ति, कुमारत्वं, युवत्वं तथा जरा च अस्मिन् देहे भवति। तत्र परिवर्तनानि दृश्यन्ते, परन्तु तथापि तत्र आत्मा तु समानः एव। अत्र यदा अहं बाल्यकाले अहं यथा अहम् इति यादृशः भावः आसीत्, स एव भावः अधुना अपि वृद्धत्वे अथवा तरुणावस्थायां च स एव भावः भवति अस्मासु। परन्तु अस्माकं शरीरस्य तु परिवर्तनं भवति एव। तथैव देहान्तरप्राप्तिः अपि यदि अपरशरीरं वयं प्राप्नुमः, तत्रैव स एव भावः भवति इति तत्र तात्पर्यम्। अत्र पुनः द्वितीयं वाक्यं पश्यामः चेत् तत्र धीरः न मुह्यति, तत्र पण्डितः न शोकं करोति। यदि कौमारयौवनजरानां परिवर्तनं भवति शरीरे, तत्र आत्मनः परिवर्तनं न भवति, अहम् इति भावः तथैव भवति। तथैव आत्मा देहान्तर प्राप्तौ अपि आत्मा तथैव भवति इति तत्र तात्पर्यम्। ये तद् जानन्ति सः ते धीराः अथवा पण्डिताः भवन्ति, ते न मुह्यन्ति अथवा ते शोकं न कुर्वन्ति इति तत्र अर्थः। So those who know this truth, they will not worry इति तत्र अर्थः। अत्र एकवारं भाष्यं पश्यामश्चेत्, अत्र देहः अस्य अस्ति इति देहि, तस्य देहिनः देहवतः। So देहिनः नाम देहवतः, अत्र देहवत् तस्य षष्ठी एकवचनं देहवतः, तन्नाम आत्मनः इति तत्र विवरणम्। अस्मिन् वर्तमाने देहे यथा नाम येन प्रकारेण कौमारं कुमारभावः, कौमारं यौवनं जरा, तत्र कौमारं नाम कुमारभावः बाल्यावस्था इति अर्थः, यौवनं नाम यूनः भावः मध्यमावस्था, जरा नाम वयोहानिः जीर्णावस्था इत्येताः तिस्रः अवस्थाः अन्योन्यविलक्षणाः. So all these three stages are completely different from each other. So there is no similarity between them. So all these three are different. तासां प्रथमावस्थानाशे न नाशः, द्वितीयावस्थोपजनेन उपजननम् आत्मनः. So there is no birth, there is no death, because the first stage is going away, because of there is no death for the Atma. Similarly, while entering into the second stage, there is no birth for the Atma. So we never die and burn again. We stay as it is, but only our shariram keeps changing. That's what he tries to say here. So tasam prathamavasthanashe na nashah atmanah na nashah, द्वितीयावस्थोपजने न आत्मनः उपजननम्। किं तर्हि अविक्रियस्य एव द्वितीय-तृतीया अवस्थाप्राप्तिः आत्मनः दृष्टा। तद्वत् एव आत्मनः परिवर्तनं न दृष्टम्। यत्र द्वितीयायाः तृतीया अवस्था प्राप्तौ पुनः तत्रापि आत्मनः विक्रियत्वं न दृष्टम्। अत्र अविक्रियस्यैव आत्मनः द्वितीय-तृतीयावस्थाप्राप्तिः दृष्टा इति उक्तम्। अतः that means there is no change seen in the Atma even when it transforms from द्वितीया stage, from the second stage to the third stage. So तथा अर्थः। पुनः तथा तद्वदेव देहात् अन्यः देहः देहान्तरम्, अत्र देहात् अन्यः देहः देहान्तरम्,
तस्य प्राप्तिः देहान्तरप्राप्तिः अविक्रियस्यैव आत्मनः देहान्तरप्राप्तिः इति अर्थः. So similarly, for Atma, the Dehantara Prapti is also the same way for Atma. So that's a Tatparyam here. Again, Dhiraha, Dhiman iti tatra arthaha, atra Panditaha iti arthaha, tatra evam sati muhyati na, evam sati na muhyati na moham apadyate, saha moham na prapnoti इति तत्र अर्थः. अस्तु, अग्रे यद्यपि आत्मविनाशनिमित्तो मोहः न सम्भवति नित्यः आत्मा इति विजानतः, तथापि शीतोष्णसुखदुःखप्राप्तिनिमित्तः मोहः लौकिकः दृश्यते. सुखवियोगनिमित्तः मोहः, दुःखसंयोगनिमित्तश्च शोकः. इत्येतद् अर्जुनस्य वचनमाशङ्क्य भगवान् आह. So here it is clearly said, for Atma is Nityaha, Atma Nityaha, only the stages are different than the Shariram. The same way the Sharirams are different. That's what it says. So this is fine. Shitoshna Sukha Dukkha Dukkani Panditaha api Anubhavanti eva khalu iti yadi prashnaha bhavati chet tatra uttaram tu Agrimashlokaha iti tatra uchyate. So you say that you don't need to worry about any of these things. But anyway, in this world, we experience Shitam, Mushnam, Sukham, Dukkham. Even the Pandita will also experience the same thing. Isn't it? If that is a question, then the next shloka follows. हरि ओम् महोदय. हरि ओम्. अत्र देहः आत्मा इति भवद्भिः उक्तम्, परन्तु अत्र देहे एतानि सर्वाणि कौमारं जरा यौवनं सर्वाणि अत्र भवन्ति चेत् अत्र तानि अपि अत्र आत्मनः भवति वा? एवं सति तेषां नाशनं कथम् इति. प्रथमं देहः आत्मा नास्ति. देहः आत्मा नास्ति. देहः यस्य अस्ति सः आत्मा. अत्र देही एव आत्मा भवति. देहः आत्मा न. देहः नाम शरीरम्. So these are the two terminologies we should understand. Dehaha means shariram. So sharire, अस्मिन् शरीरे कौमारं यौवनं जरा एते भावाः भवन्ति. अत्र देही मीन्स् यस्य देहः, यस्य शरीरम् अस्ति सः देही. दट् इस् द आत्मा. द शरीरं बिलाङ्ग्स् टु आत्मा. अवगम्यते वा? अस्तु महोदय. नमस्ते महोदय. नमस्ते. See, you said about that heat and cold, sukha dukkha and all that. How is what is the thing? How does the dhiraha get over this? What is the secret to it? That's what is discussed in the next shloka. So here, what if I? That's what. How? Yeah. Here, the Shankara says that the next shloka is for this particular question. So, what if Arjuna asks, even Dhira, the Pandita, may also experience the heat and cold. So, how he overcomes that? So, if he asks that question, the next shloka is the answer for that. That's what Shankara says here and concludes the Vyakhyanam. Another doubt I have. See, the Dhira also, in one life, he may not achieve that, he may not become a Dhira, no? It will be over a period of several lives, perhaps, yeah? So, that also, there must be a process, no? That is the secret to success, I feel. Yeah, that's the next shloka. Maybe we can discuss that actually. Yeah. No, so here, out of curiosity, that's correct. But that's what actually discussed in the second shloka and the next shloka. And here, to become Dhira, it doesn't necessarily nowhere it said that we need to take multiple births. It depends on how you practice. Okay, depending on the past records.
Past Okay. records. Yeah. Right. धन्यवादः Yeah, महोदय. धन्यवादः. हरि ओम्. नमस्कारः महोदय. नमस्कारः. अत्र कौमारं यौवनं जरा एतत् सर्वं देहस्य भावः इति भवान् उक्तवान्. आम्. परन्तु आत्मा न जानाति इति मन्ये. सत्यं वा? No, here it is the देहस्य drishtantam. भावः It आत्मा says न जानाति. you experienced all these three stages, but still you are the you, right? You Correct. That experienced you is younger different. age. That you, the deha. That Veda Right? is not coming about. Yeah, it's not talking about that. As you feel, yes, you are the same in all these three stages. The Atma is same in the all dehas. So that is trying to give the comparison. So, परन्तु mhm. but during old age or I mean परिवर्तनं कृतम् अपि चेत् still able to know what किम् अभवत् कौमारे किम् अभवत् यौवने किम् अभवत् इति विषयं वयं अनुभवः किल. Ama. परन्तु आत्मा So that is what it said actually. So परन्तु you witness all. Yeah, you witness all these three stages, and you know what has happened in the older age and younger age and the middle age and the older age. And you become constant and you experienced all these three stages. The same way Atma experiences all the deha, all the janmas. Oh, so it's only a simile given. It's a It doesn't mean that Atma experiences. No. It's not that way. It just says that as you experience all these three stages, As you experience the stages the of same life, way, Atma experience, same way stages of Atma is a common which experiences the various births. many deha. Correct. So it's only a simile. He doesn't say that Atma carries the bhava of the deha. It's a drishtantam. That's what is clearly mentioned in the previous one. It says tatra katham atma nityaha. So how do you say the Atma is eternal? Then the drishtantam, the drishtantam is the next shloka is the drishtantam. That is our current shloka. That is the example that which explains how Atma is nitya. So as you are constant in all the different stages, this Atma is constant for all different births. Okay. अस्तु महोदय, अवगम्यते. अस्तु. धन्यवादः. अत्र किं ज्ञायते इति चेत् अस्मिन् श्लोके पूर्वतनश्लोके अस्माभिः ज्ञातम् आत्मा नित्यः इति. किमर्थम्? अहं पूर्वमपि आसम्, अधुनापि अस्मि, अग्रे अपि भविष्यामि इति. अस्मिन् श्लोके आत्मनः किं लक्षणम् उच्यते इति चेत् अत्र आत्मा निर्विकारः इति उच्यते. इत्युक्ते अत्र शरीरं विकारसहितं भवति. अत्र कौमारं यौवनं जरा एवं विकाराः शरीरस्य भवन्ति. इत्युक्ते अनात्मनः एते विकाराः भवन्ति, परन्तु आत्मनः एते विकाराः न भवन्ति. अतः विकाररहितः आत्मा इत्युक्ते निर्विकारः आत्मा, सविकारः अनात्मा. So this is the single line definition that we get for Atma from this shloka. So from previous shloka we understand Atma Nityaha, Anatma Anityaha. From this shloka we understand Atma Nirvikaraha, Anatma Savikaraha. That is all for today. Thank you all for watching this video online. If you have any feedback or if you have any suggestions, put them on the comment section. There is a feedback form in the description. You can also fill the feedback form. That can help to fine tune our future sessions. And if you like this video, please like this video and share this with your friends and interested people. And let us meet in the next session. Dhanyavadaha.